कृष्ण व्याकरणं प्रोक्तं तस्मात् नमो नमः वाक्यकारं वररुचिं कारं पतञ्जलिं पाण्डुं चित्रकारं च प्रणतोऽस्मि मुनित्रयं मुनित्रयं नमस्कृत्य परिभाव्य च वैयाकरण सिद्धान्त कौमुदीयं विरच्यते वयं यत्पर्यन्तं पठितवन्तः ध्वनिः श्रूयते न? अस्तु, तर्हि अत्र अग्रिमं सूत्रमस्ति सुवास्त्वादिभ्यः अन्न इति सूत्रं वयं पठितवन्तः. सुवास्त्वादिभ्यः अन्न इति सूत्रानन्तरम् अग्रिमं सूत्रमस्ति किं सूत्रमस्ति रोणि इति सूत्रमस्ति रोणि इति सूत्रमस्ति रोणीशब्दः रोणि इति अस्ति रोणि इति सूत्रं तस्मिन् सूत्रे अन्न इति अनुवर्तते अण् प्रत्यय अन्त अभिधे विधेयांशः अण् अस्ति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वं तत्रापि भवति यथा पूर्वं तत्र भवति तत्र तत्र किमस्ति तत्र रोणीशब्दः तत्र एवम् अस्ति लुप्तपञ्चमीकम् इदं पदम् इत्यर्थः रोणि इति तर्हि अत्र पञ्चमी विभक्ति इति अवगन्तव्यं तत्र विभक्तिप्रत्ययः तु लुप्तः अस्ति तत्र रोणीशब्दान्तात् तदन्तात् च अण् इति अस्ति रोणिप्रत्ययान्तात् तदन्तात् च अण् भवति इति अस्ति अण् प्रत्ययविधायकं सूत्रमस्ति तत्र रोणीशब्दात् तदन्तात् च अण् अस्तु तर्हि तत्र कूप अण्यः अपवादः इति उक्तं कूप अण्यः अपवादः अर्थात् पूर्वोक्त कूपार्थक अञ् इति पूर्वम् उक्तमस्ति तस्य अपवादः अस्ति इति अर्थात् तृतीयान्त रोणीशब्दात् पुनः तदन्तात् प्रातिपदिकात् च केवलं रोणीशब्दात् इति न केवलं रोणीशब्दः नास्ति रोणीशब्दः यस्य अन्ते भवति तदन्तात् च रोणीशब्दः यस्य अन्ते भवति तदन्तात् च तदेव सूत्रे शब्दद्वयमुक्तं किं किं तदन्तादिति वस्तुतः प्रत्ययविधौ तदन्तग्रहणं नास्ति इति कश्चन नियमः अस्ति यत्र प्रत्ययानां विधिः भवति तत्र प्रत्ययग्रहणे तदन्तविधिः न इति परिभाषा अस्ति परन्तु एषः विशेषनियमः तत्र एतस्मिन् विषये येन विधिस्तदन्तस्य इति सूत्रस्थ भाष्यात् इह प्रत्ययविधावपि तदन्तविधिरिति भावः अत्र विशेषनियमः कृतः इति अस्ति तद् महाभाष्ये एतस्मिन् विषये प्रतिपादितं कुत्र येन विधिस्तदन्तस्य इति सूत्रस्थ भाष्यात् इति येन विधिस्तदन्तस्य इति सूत्रे भाष्ये तत्र किम् उक्तं यत्र प्रातिपदिकस्य ग्रहणं भवति केवलं प्रातिपदिकस्य ग्रहणं भवति प्रातिपदिकस्वरूपस्य ग्रहणं भवति सूत्रेषु शास्त्रेषु तत्र
तदन्तविधिः न भवति। अत्र तु तथा नास्ति, अत्र प्रातिपदिकग्रहणं नास्ति, अत्र तु विभक्त्यन्तरूपमस्ति, केवलं लुप्तविभक्तिः अस्ति। अर्थात् पूर्वमेव उक्तं तत्र लुप्तपञ्चमीकमस्ति इत्यर्थः। केवलं प्रातिपदिकग्रहणं नास्ति अत्र, रोणि इति केवलं प्रातिपदिकं नास्ति, केवलं प्रातिपदिकं नास्ति। अत्र किमस्ति? लुप्तपञ्चमीकमिदम् इति उक्तम्। अर्थात् पञ्चमी विभक्तिकः शब्दः अस्ति अत्र दत्तः। यत्र विभक्त्यन्तशब्दः भवति तत्र किं नास्ति? अयं नियमः नास्ति। कः नियमः नास्ति? प्रत्ययविधौ तदन्तग्रहणं न इति इति विधिः तत्र नास्ति। कुत्र नास्ति? तत् केवलं यत्र प्रातिपदिकग्रहणं भवति शास्त्रे, केवलं प्रातिपदिकस्य ग्रहणं भवति, तत्रैव अयम् इयं परिभाषा प्रवर्तते। कीदृशी परिभाषा? प्रत्ययविधौ तदन्तग्रहणं न इति परिभाषा, यत्र शास्त्रे केवलं प्रातिपदिकस्य ग्रहणं भवति तत्रैव अपेक्षितमस्ति। यत्र परिनिष्ठितं रूपं भवति, अर्थात् प्रकृतिप्रत्यययुक्तं परिनिष्ठितं रूपं यत्र भवति, तत्र अयं नियमः नास्ति। तत्र प्रत्ययग्रहणे तदन्तग्रहणं भवति। यत्र परिनिष्ठितं रूपं भवति तत्र प्रत्ययग्रहणे तदन्तग्रहणं भवति। ज्ञातम्? इति तत्र नियमः। तेन कारणेन अत्र रोणीशब्दादपि भवति, अत्र रोणीशब्दादपि भवति, तर्हि परिभाषानियमः कः अस्ति? यत्र प्रातिपदिकं भवति शास्त्रे, प्रातिपदिकस्य उल्लेखः भवति चेत् तत्र प्रत्ययविधौ तदन्तविधिः न। परन्तु यत्र परिनिष्ठितं रूपं भवति तत्र प्रत्ययविधौ तदन्तग्रहणम् अस्ति इति। तत्र एतत् कुत्र प्रतिपादितमस्ति? येन विधिस्तदन्तस्य इति सूत्रे भाष्ये एतस्मिन् विषये प्रतिपादितमस्ति। तेन किं भवति? तेन अत्र अत्र किमस्ति? अत्र केवलम् अनन्तरं तदन्त, यदा उभयत्रापि अत्र किं भवति? केवल रोणीशब्दादपि प्रत्ययः भवति, तदन्त रोणीशब्दादपि प्रत्ययः भवति इति तस्य आशयः। तर्हि तत्र एवं नियमः अस्ति। तर्हि तदुक्त प्रत्ययग्रहणे तदन्तग्रहणं न इति नियमस्य अत्र प्रवृत्तिः नास्ति इति आशयः। अस्तु, तर्हि अग्रे गच्छामः। किं रूपमस्ति? रौण। प्रथमः शब्दः केवल रोणीशब्दाद् रौण इति शब्दस्य व्युत्पत्तिः भवति। केवल रोणीशब्दाद् रौण किमस्ति? रोण किमस्ति? रोणीशब्दः, रोणीशब्दात् रोणीशब्दः तत्रापि रोण्याः अदूरभवः कूपः इत्यर्थे अस्ति। रोण्याः अदूरभवः कूपः, रोणी नाम कश्चन किञ्चित् नगरमस्ति। रोणी इति नगरं कुत्रापि अस्ति, तत्र पुस्तके दत्तमस्ति। इदानीं हिसार् इति काचित् जिल्ला अस्ति, तत्र अस्ति रोणी इति, रोणी इति, तदेव रोणी इति उच्यते इति वदति। इदानीं कुत्रापि कर्णाटके स्यात् एतत्, अथवा सिर्सा इति वदति कर्णाटकस्य। अस्तु, तर्हि तत्र प्राचीनं स्थानमस्ति, तत्र एकः कूपः, रोण्याः अदूरभवः कूपः इत्यर्थे रोण्याः अदूरभवः कूपः इति एकः अर्थः तत्र उक्तः। चतुर्षु वर्षेषु अपि वक्तुं वयं शक्नुमः। बालमनोरमायां तु रोण्या निर्वृत्तः कूपः इति दत्तः अस्ति, परन्तु तन्न जायते,
एनीवे तदपेक्षया रुणी रुण्याः अदूरभवः कूपः इति किञ्चित् युज्यते कारणं रोणी कस्यचित् नाम न दृश्यते अत्र रौणी इति कस्यचित् नगरस्य नाम तर्हि तस्मात् पार्श्वे यः अदूरभवः अदूरभवः इत्यर्थे तत्र किं भवति तत्र तत्र तस्मात् अण्प्रत्ययः भवति तर्हि रोणी रोण्याः अदूरभवः कूपः इत्यर्थे रोणी शब्दात् अण्प्रत्ययः नकारलोपः यस्येति च इति ईकारस्यापि लोपः आदिवृद्धिः तर्हि रौण अ रौण इति रूपं भवति रौण रौणः रौणः इति रूपं भवति रौणः प्रथमं रूपं रौणः द्वितीयम् उदाहरणमत्र दत्तमस्ति आजकरौणः इति तदन्तस्य उदाहरणम् पूर्वमुक्तं तत् केवल रौणी शब्दाद् इत्यस्य उदाहरणं द्वितीयम् उदाहरणमस्ति तदन्त रौणी रौणी शब्दान्त तत्र आजा आचकशब्दस्य अन्ते रोणी शब्दः अस्ति आचकरोणी तत्र तत्र अजगरोणी अजगरोणी नाम कश्चन अजगरोणी नाम कश्चन कस्यचित् नाम अस्ति अजगरोणी अजगरोण्या निर्वृत्तः कूपः अजगरोण्या निर्वृत्तः कूपः इत्यर्थे किं भवति अजकरुण्या निर्वृत्तः कूपः इत्यर्थे आजकरौणः इति रूपम् आजकरौणः तत्र कस्यचित् नाम अस्ति कस्यचित् नाम अस्ति किम् आजग आजग अजगरौण अजगरोणी इति कस्यचित् नाम अजगरोणी इति तस्य तेन कृतः तर्हि कथं भवति अजगरोणी इति शब्दात् एवमेवं भवति अण्प्रत्ययः नकारस्य लोपः अजगरोणी इत्यस्य ईकारस्य लोपः यस्येति च आदिवृद्धि तर्हि आजगरौण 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 इति रूपं भवति आचकरौण इति रूपं भवति तदि तदनन्तरम् इदानीं पश्यतु रोणी इति सूत्रं समाप्तं रोणी शब्दात् तदन्तात् च अण् कूपान्यापवादः रौणः आचकरौणः समासप्रत्ययविदौ प्रतिषेधः इति वयं प्रत्ययग्रहणे तदन्तग्रहणमस्ति परन्तु तत्र समासप्रत्ययविधौ प्रतिषेधः इति उक्तं तत्र समासप्रत्यय तद् स नियमः प्रातिपदिक प्रत्ययग्रहणे प्रत्ययविषये तत्र तत्सर्वं मया प्रतिपादितं तावदेव अस्मिन् विषये मया वक्तव्यमस्ति अग्रिमं सूत्रं प्रति गच्छामः कोपधात् च कोपधात् च कोपधात् च इति द्विपदं सूत्रम् विधेयांशः अन्न विधेयांशः अन्न अन्न इति अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकाद् इत्यादि अधिकाराः कोपधः इत्युक्ते कः अर्थः ककारः यस्य उपधायामस्ति सः कोपधः ककारः उपधायामस्ति इति कोपधः अलुन्त्यात् पूर्व उपधः ककारः उपधायां यस्य अस्ति सः कोपधः कोपधः तर्हि तत्र यस्य उपधायां ककारः भवति तादृशकोपधान्तात् प्रातिपदिकात् कोपधान्तात् प्रातिपदिकात् किं भवति चातुरार्थिक अण्प्रत्ययः स्यादित्यर्थः अण्प्रत्ययः अण्प्रत्ययः भवति
कोपधात् प्रातिपदिकात् कोपधात् प्रातिपदिकात् ककारः यस्य उपधायाम् अस्ति तादृशात् प्रातिपदिकात् किं भवति चादुरर्थिके अर्थे किं भवति अण् स्यात् इत्यर्थः अण् स्यात् सूत्रार्थः तु तावदेव अस्ति अत्र अर्थः स्पष्टः इति कृत्वा न तु बालमनोरमायां वा अथवा उभयत्रापि न दत्तम् इदमपि इदम् इयम् अयं नियमः अपि अन्यः अपवादनियमः तत्र उक्तम् अन्यो अपवादः इति अन्यो अपवादः इति उक्तम् अन्यो अपवादः इति अयमपि अन्यप्रत्ययस्य अपवादः अस्ति कर्णच्छिद्रकः कूपः कार्कवाकवं त्रैशङ्कवम् इति उदाहरणत्रयं दत्तम् कर्णच्छिद्रकः कस्यचित् नाम अस्ति कर्णच्छिद्रकः एतादृशनामानि कर्णच्छिद्रकः इति भवता मरा अत्र ये महाराष्ट्रे निवसन्ति तेषां कृते एतादृश शब्दाः अपरिचिताः न भवन्ति अत्रापि जीप् तोडे इत्यादिकं भवन्ति वाघमारे जीप् तोडे इत्यादि जनाः भवन्ति अत्रापि इति कृत्वा कर्णच्छिद्रः इति भवतां कृते नवीनः शब्दः न स्यात् कर्णच्छिद्रः इति कान्तोडे इति भवति कर्णच्छिद्रः इति भवति तर्हि कस्यचित् नाम अस्ति कर्णच्छिद्रः इति कस्यचित् नाम तेन कर्णच्छिद्रकः कर्णच्छिद्रक एव कर्णच्छिद्रकः इति कस्यचित् नाम यः बालकानां बालिकानां कर्णे छेदं करोति छिद्रं करोति सः स्यात् कर्णच्छिद्रकः कस्यचित् ग्रामे स्यात् एकः अथवा कस्यचित् नामस्य कर्णच्छिद्रकः कर्णच्छिद्रकेण निर्वृत्तः कूपः कर्णच्छिद्रकेण निर्वृत्तः कूपः तत्र पश्यतु कर्णच्छिद्रक इति प्रातिपदिकम् कर्णच्छिद्रक इति प्रातिपदिकम् कर्णच्छिद्रकप्रातिपदिकस्य उपधायां ककारः अस्ति कारण अन्तिमवर्णः अकारः कर्णच्छिद्रकशब्दस्य ततः पूर्वतनः वर्णः ककारः तर्हि कोपधः कोपधः अस्ति अन्तिमवर्णात् पूर्ववर्णः ककारः तेन कोपधः तर्हि कर्णच्छिद्रकः कर्णच्छिद्रकशब्दात् अण्प्रत्ययः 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 तर्हि ततः पुनः अन्यसर्वप्रक्रिया समाना अस्ति आदिवृद्धि अनन्तरं यस्येति च इति अकारलोपः आदिवृद्धि तर्हि कर्णच्छिद्रक अकर्णच्छिद्रक कर्णच्छिद्रकः कूपः इति भवति अपरमेकमस्ति कस्यचित् नगरस्य नाम अस्ति किमस्ति शब्दः कः कार्कवाकवम् इति शब्दः कृकवाकः नाम कश्चन कृकवाकः कस्यचित् नाम अस्ति कृकवाकः कृकवाकु कृक अकारान्त उकारान्तशब्दः कृकवाकु कृकवाकु इति शब्दः कृकवाकु इत्यत्र कृकवाकुना निर्वृत्तं नगरं स्यात् कृकवाकुना निर्वृत्तं नगरम् अथवा कृक पश्यतु अत्र किञ्चित् मम पुस्तके किञ्चित् एवं अहं तत्रापि दुष्टं पश्यामि कृकवाकुना निर्वृत्तः कूपः चेत् पुल्लिङ्गशब्देन भवितव्यं भवति कार्कवाकवः इति भवति कार्कवाकवमिति नगरं स्वीकरणीयं यदि कूपः इति स्वीकरोति कार्कवाकवः इति पुल्लिङ्गे भवति अस्तु तर्हि तत्र यदि वयं
पश्यामः कृकवाकुना निर्वृत्तं नगरम् इति पश्यामः. कूपः इति करोति चेत् पुल्लिङ्गे करणीयं, कृकवाकवः इति करणीयं भवति. तद् भवन्तः भवताम् इच्छानुसारं करोति. अतः अस्माकम् अत्र कृकवाकवम् इति अस्ति, कृकवाकवं. तत्र न जानामि अहं, तत्र मनोरमायामपि एवमेवं दृश्यते, कृकवाकुना निर्वृत्तः कूपः इति दृश्यते. परन्तु तद् नपुंसकलिङ्गे पुनः कथं प्रयोगः कृतः इति दोषः वा न जानामि. कूपम् इति नपुंसकलिङ्गे अस्ति वा तदपि न जानामि, न स्यात्. कूपः इत्येव तत्र किञ्चित् विशेषणविशेष्य भेदः दृश्यते. यदा कूपः इति अस्ति चेत् कृकवाकवः इति आवश्यकं, कृकवाकवम् इति करोति चेत् नगरम् इति करणीयं भवति इति अस्ति. कूपम् इति नपुंसकलिङ्गे तु मम परिचयतः शब्दः नास्ति. अस्तु, एनिवे अहं तु नगरम् इत्येव विवरणं करोमि. कृकवाकुना निर्वृत्तं नगरम् अथवा कृकवाकुना निर्वृत्तः कूपः चेत् तत्र एवं भवति. अन्य सर्वं पूर्ववत्. तत्र ओर्गुणः इति गुणः भवति, तदनन्तरं पुनः अवादेशः भवति, तदनन्तरं कृकृ इति तत्र आदिवृद्धिः भवति, कार्य कार्क कार्कव इति भवति तत्र, तर्हि पुनः कार्कवाकवम् इति भवति तत्र, तत्र एवं रूपं भवति. अस्तु, यदि नपुंसकलिङ्गे अस्ति तर्हि सुप्रत्ययः अवादेशे पूर्वरूपे कार्कवाकवम् इति भवति, अन्यथा भवन्तः पुल्लिङ्गे चेत् सुप्रत्यये ऋत्वे विसर्गे तत्र एतद् भवति इत्यर्थः. अस्तु, अग्रे पश्यामः. अग्रिममस्ति त्रैशङ्कवम् इति रूपमस्ति. त्रैशङ्कवं त्रिशङ्कुना निर्वृत्तम् इत्यर्थे त्रैशङ्कवम् इति रूपं. किमस्ति? त्रिशङ्कुना निर्वृत्तम् इत्यर्थे त्रिशङ्कुशब्दात् अण्प्रत्ययः. त्रिशङ्कुशब्दात् अण्प्रत्ययः, त्रिशङ्कुशब्दात् अण्प्रत्ययः भवति चेत् त्रिशङ्कु आ आदिवृद्धि, त्रैशङ्कु आ ओर्गुणः इति सूत्रेण गुणः, सो त्रैशङ्को आ त्रैशङ्को आ अवादेशे त्रैशङ्कव त्रैशङ्कव सुप्रत्ययमादेशे त्रैशङ्कवः त्रैशङ्कवम् इति भवति रूपम् इति तावदुक्त्वा अग्रिमं सूत्रमस्ति. अग्रिमं सूत्रं किञ्चित् दीर्घं सूत्रमस्ति. तत्र अहं पश्यामि सप्तदश प्रत्ययाः एकस्मिन् सूत्रे विधीयन्ते. सप्तदश प्रत्ययाः सप्तदशगणाः, सप्तदश प्रत्ययाः सन्ति, गणः अपि सप्तदश. तर्हि प्रथमप्रत्ययः प्रथमगणेन प्रथमगणपठितशब्देभ्यः, द्वितीयः प्रत्ययः द्वितीयगणपठितशब्देभ्यः, तृतीयः प्रत्ययः तृतीयगणपठितशब्देभ्यः एवम् अस्माभिः ज्ञातव्यम् चतुरार्थिकार्थे. तत्र प्रत्ययाः के के भवन्ति इति पश्यतु. वुञ्जन् कठ जिलसेनिरडज्ञिनिय पञ्चोर् इति एतावत्पर्यन्तं कोपर्यन्तं प्रत्ययाः. एकवारम् अहं प्रत्ययान् वदामि. बालमनोरमायाम् अस्ति एते प्रत्ययाः, भिन्नं भिन्नं दत्तमस्ति, पश्यतु. वुञ्ज झन् क ठच् इल स इनि र ठञ् ण्य य फक् फिञ् इञ् ञ कक् ठक् एतेषां सप्तदशानां सप्तदशानां द्वन्द्वात् प्रथमा बहुवचनम् इति उक्तं. तत्र द्वन्द्वसमासः अस्ति एतेषां. तर्हि तदस्ति, पुनरेकवारं के के प्रत्ययाः
बुन्य छण का ठच इला सा इनि रा ठन्य न्य या थक फिन इन न्य कक ठक एवं सप्तदश प्रत्ययाः भवन्ति अत्र सप्तदश प्रत्ययाः अनेन सूत्रेण विधीयन्ते सप्तदश प्रत्ययाः विधीयन्ते एतद् एवं वदामः किं वदामः जम्बो जम्बो सूत्रमस्ति तर्हि एवम् एवं सामान्यसूत्रं नास्ति तर्हि तत्र के गणाः के पठिताः शब्दाः न गणाः सन्ति एते सर्वे गणाः अरिहण कृशाश्व ऋष्य कुमुद काश तृण प्रेक्ष अश्मन् सखि संकाश बल पक्ष कर्ण सुतंगम प्रगदिन वराह कुमुद इति गणः तर्हि एकैकस्य एवमेवं पश्यतु तत्र अरीहण कृशाश्व ऋष्य कुमुद काश तृण प्रेक्ष अश्म सखि संकाश बल पक्ष कर्ण सुतंगम प्रगदिन वराह कुमुदादिभ्यः इति एतस्य सूत्रस्य कंठस्थीकरणं बहु योग्यं भवति यदा केनापि सह कलहं करोति चेत् तस्मै एकवारम् एकवारं सूत्रं श्रावयति तर्हि सः पुनः किमपि न वदति पुनः सः बोधशून्यः भवेत् तर्हि एतस्य सूत्रस्य द्वितीयभागं पठितुं किञ्चित् सरलमस्ति परन्तु प्रथमभागः किञ्चित् कठिनः अस्ति वुञ्चन् कठ जिल सेनि रट जिनिया य फक् फिञ्ञ कक्ठको अरिहण कृशाश्व ऋष्य कुमुद काश तृण प्रेक्षाश्म सखि संकाश बल पक्ष कर्ण सुतंगम प्रगदिन वराह कुमुदादिभ्यः इति वयं पश्यामः इदानीम् एकैक गणं पश्यामः एकैकस्मिन् गणे के शब्दाः तथा के के प्रत्ययाः भवन्ति इति तर्हि विषयः स्पष्टः सप्तदश किमस्ति तत्र तद्धिताः अनन्तरं ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वम् अत्रापि यथा पूर्वं भवति तत्र भेदः नास्ति तर्हि प्रथमः प्रत्ययः कः अस्ति प्रथमः प्रत्ययः अस्ति बुञ्ज प्रथमः गणः अस्ति अरिहण अरिहण अरिहणादिगणः तदेव तत्र उक्तम् अरिहणादिभ्यो बुञ्ज इति अस्ति अरिहणादिभ्यो बुञ्ज अरिहणादिभ्यो बुञ्ज अरिहणगणे द्रुघण द्रुहण फलक उलन्द किरण सांपरायण क्रोष्टायण सामान्यतः सर्वे बहवः शब्दाः अधिकशब्दाः तत्र नकारान् न अन्ते भवति न नकारान्तः परन्तु न औष्ट्रायण अस्ति त्रैगर्तायणः अस्ति मैत्रायणः अस्ति भासायणः अस्ति एवं भिन्नभिन्नशब्दाः तत्र एवं भवन्ति तत्र ते सन्ति तत्र अरिहणादि गणः तर्हि अरिहणशब्दः अरिहणेन निर्वृत्तम् अरिहणेन निर्वृत्तम् इत्यर्थे अरिहणेन निर्वृत्तम् इत्यर्थे नगरम् इत्यर्थे अरिहणशब्दात् बुञ् प्रत्ययः अरिहणशब्द एकैकम् उदाहरणं पश्यामः अरिहणशब्दात् बुञ् प्रत्ययः तर्हि अरिहण भू ञकारस्य इत् भवति युवोरनाकौ युवोरनाकौ इति सूत्रेण अक आदेशः अरिहण अक यस्येति च इति अकारलोपः आदिवृद्धि कर्णञित् अस्ति खलु आदिवृद्धि आरिहणक इति रूपं भवति आरिहणक इति प्रातिपदिकम्
അരിഹണേന നിർവൃത്തം നഗരം ആരീഹണകം സുപ്രത്യയ അമാദേശ പൂർവരൂപേ ആരീഹണകം ഇതി രൂപം ഭവതി അതി അരിഹണോ നാമ കശ്ചന തേന നിർവൃത്തം ഇത്യർത്ഥേ ദ്വിതീയമസ്തി കൃഷാശ്വാദിഗണഃ കൃഷാശ്വാദിഗണാത് कः प्रत्ययः भवति छण् इति प्रत्ययः भवति छण् कृशाश्व अरिष्ट अरिष्म वेमन विशाल लोमश रोमश रोमग लोमग शबल कूडवर्चल सुवर्चल सुगर सुगर प्रातर सदृश पुरग पुराग मुख इत्यादि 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 शब्दाः भवन्ति पुत्र कृशाश्वगणः कृशाश्वगणे तर्हि तस्य प्रक्रिया कथं भवति कृशाश्वेन कृशाश्वेन निर्वृत्तम् कृशाश्वेन निर्वृत्तम् इत्यर्थे कश्चन एतस्य नाम वदति भागवते अस्ति एतस्य नाम कृशाश्वस्य कृशाश्वस्य नाम भागवते अस्ति संयमो नाम कश्चन ऋषिः तस्य पौत्रः सहदेवो नाम अपरः तस्य पुत्रः एषः कृशाश्वः इति कृशाश्वः तर्हि कृशाश्वेन निर्मितं नगरम् इत्यर्थे कृशाश्वशब्दात् छण् इति प्रत्ययः नकारस्य इत्संज्ञा चकारस्य स्थाने ईय आदेशः चकारस्य स्थाने ईय आदेशः कायनेयिनि तर्हि किं भवति कृशाश्व ईय आदिवृद्धि कार्श्व कार्य भवति कृ कार्य भवति कृकार भवति कृकार भवति चेत् कार्श्व इति भवति कार्श्व कार्श्वाश्व इय यस्य इति चेत् कारलोप कार्श्वाश्वीय कार्श्वाश्वीय इति शब्दः कार्श्वाश्वीयम् इति कार्श्व सुप्रत्यये अमादेशे पूर्वरूपे कार्श्वाश्वीयम् इति रूपं भवति कार्श्वाश्वीयम् इति रूपं भवति अग्रिमम् उदाहरणम् अग्रिमं गण अग्रिमः गणः ऋष्यादिगणः ऋष्यादिगणः ऋष्यादिगणात् कप्रत्ययः वुञ्छण्क वुञ्छण्क तृतीयः प्रत्ययः तृतीयः गणः गणस्य नाम अस्ति ऋष्यादिगणः ऋष्यादिगणे ऋष्यान्यग्रोथ शर निलीन निधान परिगूढ इत्यादि शब्दाः भवन्ति केचन अधिकशब्दाः सन्ति खण्ड दण्ड परिवृत वेणु वीरण अरडु परिदश बहुशब्दाः सन्ति तत्र तर्हि तत्र एवं तत्र ऋष्यादि गणाद् पठितशब्देभ्यः किं भवति ऋष्यशब्दः ऋष्यकः ऋष्याः सन्ति अस्मिन् देशे ऋष्याः इति मृगविशेषः ऋष्याः इति मृगविशेषः ऋष्य कृष्णसाररुरुन्यङ्गुरङ्गुशम्बररौविषाः गोकर्णपृषदै न ऋष्य रोहिताश्चमरो मृगाः इति हिरण हिरणः अस्ति खलु हरिणः हरिणपर्यायवाचकशब्दः अस्ति ऋष्य
ऋष्यशृङ्गः इति अस्ति खलु ऋष्यशृङ्गः ऋष्यशृङ्गः इति भवति ऋष्यस्य शृङ्गः इव शृङ्गः ऋष्यशृङ्गो नाम कश्चन ऋषिः तत्र अस्ति ऋष्यशब्दः ऋष्यशब्दस्य अत्र अर्थः तत्र कश्चन मृगविशेषः अर्थात् हिरणः तर्हि ऋष्याः सन्ति अस्मिन् देशे इत्यर्थे ऋष्याः सन्ति अस्मिन् देशे इत्यर्थे ऋष्यशब्दात् कप्रत्ययः ऋष्यशब्दात् कप्रत्ययः तर्हि तत्र किं भवति तत्र ऋष्यादिभ्यः कः कप्रत्ययः भवति तत्र किमपि रु अस्ति खलु तत्र रु अस्ति चेत् आदिवृद्धिः भवितव्यं खलु कप्रत्ययः किं रूपमस्ति आदिवृद्धिः भवति खलु कित् अस्ति खलु ककारः श्रूयते रूपे किमिति ककारः श्रूयते रूपे ककारः श्रूयते रूपे कित् नास्ति तदेव अहं पश्यन् अस्मि अत्र तस्य विवरणं किमपि अस्ति वा इति तत् किञ्चित् पार्श्वे स्थापयतु तद्रूपं तत्र किञ्चित् एकनिमेष तत्र ऋष्यकम् इति दृश्यते तत्र किञ्चित् तस्य प्रक्रियाविषये मम किञ्चित् द्रष्टव्यमस्ति मम इदानीं स्मरणस्य विषये मम द्रष्टव्यं स्यात् तो हि तद्धितप्रत्यये परे लोपः भवितव्यः न तथा नास्ति खलु ऋष्यक इति दृश्यते न ककारस्य कुत्र लोपः ककारस्य